पञ्चमः सर्गः। राक्षसी राक्षसदर्शनम्। ततः समध्यङ्गतमंशुमन्तं ज्योत्स्नावितानं महदुध्वमन्तं ददर्श धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श शीतांशुमताभियान्तम्। या भाति लक्ष्मीर्भुवि मन्दरस्था तथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुनिशाकरस्था। हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः। स्थितः खकुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेत इवोच्चशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गो रराजचन्द्रः परिपूर्णशृङ्गः। विनष्टशीताम्बुतुषारपङ्को महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः। शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः। प्रकाशचन्द्रोदयनष्टदोषः प्रवृद्धरक्षः पिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः। तन्त्रीस्वनाः कर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः। मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् स कपिः कुलानि। परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिनिक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति। ददर्शकान्ताश्च समालभन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः। महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः ह्रदो भुजङ्गैरिव निःश्वसद्भिः। बुद्धिप्रदानान् रुचिराभिधानान् संश्रद्दधानान् जगतः प्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरि यातुधानान्। ननन्द दृष्ट्वा स च तान् सुरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् स तदानुरूपान् ददर्श कांश्चिच्च पुनर्विरूपान्। ततो वरार्हासु विशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्श तारा इव सुप्रभावाः। श्रिया ज्वलन्ती स्त्रपयोपगूढा निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढा यथा विहङ्गाः कुसुमोपगूढाः। अन्याः पुनर्हर्म्यतलोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः प्रिया धर्मपरानिविष्टा ददर्श धीमान् मदनाभिविष्टाः। अप्रावृताः काञ्चन राजिवर्णाः काश्चित् परार्ध्यास्तपनीयवर्णाः पुनश्च काश्चिच्च शलक्ष्मवर्णाः कान्तः प्रहीणा रुचिराङ्गवर्णाः। ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ताः प्रसमीक्ष्य रामाः गृहेषु हृष्टा परमाभिरामा हरिप्रवीरः स ददर्श रामाः। चन्द्रप्रकाशाश्च हि वक्त्रमाला वक्त्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्श मालाः शतह्रदानामिव चारुमालाः। नत्वेव सीतां परमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधु जातां ददर्श तन्वीं मनसाभिजाताम्। सनातने वर्त्मनि सन्निविष्टां रामे क्षणान्तां मदनाभिविष्टां भर्तुर्मनःश्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम्। उष्णार्दितां सानुसृताश्रकण्ठीं पुरावरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं वने प्रनृत्तामिव नीलकण्ठीम्। अव्यक्तरेखामिव चन्द्ररेखां पांसुप्रदिग्धामिव हेमरेखां क्षतप्ररूढामिव बाणरेखां वायुप्रभिन्नामिव मेघरेखाम्। सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः।